एवं प्राप्तम् इमं राजर्षयो विदुः सकालिनेह महता योगो नष्ट परन्तप श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जना तान्यहं वेद सर्वाणि न त्वं वेत्ता परन्तप यदा यथा हि धर्मस्य ग्लानिर्भवति भारता अभ्युत्तानां धर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्मकर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्मा नैतिमामेति सोऽर्जुना ये यथा मां प्रपद्यन्ते तां भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्या सर्वशः चातुर्वर्ण्यं मया शिष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विधियकर्तारमव्ययं तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टि अयुक्तकामकारेण फले सक् तो विनय संपन्ने ब्राह्मणे गविहस्ति शुनी चपाके च पंडितासमदर्शिन ये ही संस्पर्शजा भोगा दुखयो नये ते आदिवंत नाते रमते बुद्धा